गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुदेवो महेश्वरः गुरुःसाक्षात्परब्रह्म तस्मै श्रीगुरवे नमः अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः तस्मै श्री गुरवे नमः ब्रह्म कुत्र अस्ति श्रीरामकृष्णः अङ्गुल्या पण्डितं निर्दिशन् मास्तरम् एषः अतीवनिष्ठावान् पण्डितम् नेति नेति मार्गे नेतिनेतिमार्गे समये यत्र मनः शान्तिं लभते तत्रैव ब्रह्म अस्ति राजानं प्राप्तुं राजभवनस्य सप्तमहाद्वाराणि अतीत्य अग्रे गन्तव्यम् कश्चन अभ्यागतः प्रथमद्वारस्य समीपे गत्वा दृष्टवान् तत्र एकः ऐश्वर्यवान् स्वस्य साकं गाम्भीर्येण उपविष्टवान् आसीत् तं दृष्ट्वा अभ्यागतः स्वस्य मित्रम् अपृच्छत् एषः एव राजा वा इति तत् मित्रं किञ्चिद्विहस्य न इति अवदत् एवमेव यथा यथा अन्तः अन्तः गच्छति स्म तथा तथा अधिकतराम् अधिकतरां सम्पत्तिं दृष्ट्वा अत्रैव राजा भवति वा इति मित्रं पृच्छति स्म मित्रस्य उत्तरं न इति भवति स्म किन्तु यदा सप्तद्वाराणि अतीत्य गतवान् तदा तत्रत्यं दृश्यं दृष्ट्वा सः पूर्ववत् मित्रं न पृष्टवान् राज्ञः अतुलम् ऐश्वर्यं दृष्ट्वा मुग्धः भूत्वा तूष्णीं स्थितवान् तदा तस्य स्फुरणम् अभवत् एषः एव राजा इति पुनः तस्य हृदये कोऽपि सन्देहः न उदभवत् पण्डितः मायाम् अतीत्य गम्यते चेत् भगवतः दर्शनं प्राप्तुं शक्यते श्रीरामकृष्णः जीवजगत् एषा माया सर्वं देवः एव इति अनुभवः तस्य साक्षात्कारप्राप्त्यनन्तरं भवति एतज्जगत् मायायाः क्रीडागृहम् एतत् जगत् स्वप्नवत् मिथ्या इति नेतिमार्गगामिनाम् अनुभवः भवति किन्तु भक्तस्य अनुभवः भगवत्साक्षात्कारलाभस्य अनन्तरम् एतज्जगत् एव आनन्दस्य क्रीडागृहम् इति भवति केवलं शास्त्राध्ययनेन किं प्रयोजनं पण्डिताः केवलं विचारे मग्नाः भवन्ति पण्डितः कोपि मां पण्डितः इति वदति चेत् मम जुगुप्सा भवति श्रीरामकृष्णः तस्य कृपया एव एवं भवति पण्डिताः केवलं विचारे एव प्रवृत्ताः भवन्ति केचन क्षीरस्य विषये श्रुतवन्तः सन्ति केचन तत् दृष्टवन्तः सन्ति साक्षात्कारानन्तरं सर्वं भगवन्मयं दृश्यते भगवानेव सर्वम् पण्डितः नारायणस्तोत्रपठनम् आरब्धवानस्ति परमहंसः भावपरवशः अस्ति पण्डितः भगवद्गीतायाः एतं श्लोकं पठितवान् सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः श्रीरामकृष्णः त्वम् अध्यात्मरामायणं पठितवानसि वा पण्डितः आं किञ्चित् पठितवानस्मि श्रीरामकृष्णः ತತ ಜ್ಞಾನ ಭಕ್ತಿ ಪೂರ್ಣಮಸ್ತಿ ಶಬರಿ ಉಪಾಖ್ಯಾನಂ ಅಹಲ್ಯ ಸ್ತೋತ್ರಂ ಭಕ್ತಿ ರಸ ಪೂರ್ಣೇಷತಃ ಸಹ ದೇವಃ ಏವ ಏತ ಜೀವ ಜಗತ್ ಇತಿ ಏಕತ್ರ ಉಕ್ತಮಸ್ತಿ पण्डितः परमहंसं प्रणम्य प्रस्थितवान्